Welcome to EPG Pathshala. EPG पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद् नगरात् आगतवान्। अहं हैदराबाद् नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहम् अस्मि। अद्य तद्धितश्चासर्वविभक्तिः इति सूत्रमधिकृत्य मया अध्याप्यते। अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य सङ्ग्रहेण वदामि। सूत्रार्थः, उदाहरणञ्च, सूत्रे विना नाना इत्यत्र अव्याप्तिदोषः, तत्परिहारार्थम् असर्वविभक्तावविभक्तिनिमित्तस्योपसङ्ख्यानम् इति वार्तिकं, विना नाना इत्यत्र अव्ययसंज्ञासिद्ध्यर्थं वार्तिकमिदम् आरब्धं। सर्वविभक्तिर्ह्यविशेषात् त्रलादीनाञ्चोपसङ्ख्यानम् इति वार्तिकद्वयम्। अविभक्तिः अलिङ्गमसङ्ख्यमिति च न्यासः कर्तुं न शक्यते इत्युपपाद्यते। सिद्धं तु पाठात् इति वार्तिकम्। अथवा पूर्वोक्त न्यासद्वयमपि अदुष्टम्, असर्वविभक्तिरिति न्यासोऽपि सङ्गच्छते। असर्वविभक्त्यव्ययम् इति न्यासः तत्खण्डनञ्च। परमोच्चैः परमनीचैः इत्यादौ अव्ययसंज्ञा सिद्धिः, अव्ययमिति महदीयं संज्ञा क्रियते इति एते मुख्याः अंशाः अस्मिन् पाठे भवन्ति। उपोद्घातः इदानीं मया उच्यते। तद्धितश्च सर्वविभक्तिः, तद्धितः च असर्वविभक्तिः इति पदच्छेदः। असर्वविभक्तिः तद्धितः अव्ययसंज्ञः स्यादिति सामान्यतः सूत्रस्य अर्थः। ततः तत्र इत्यादीनाम् अव्ययसंज्ञा अनेन सूत्रेण प्रवर्तते। अस्मिन् सूत्रे कश्चन अव्याप्तिदोषः प्रदर्श्यते। विना नाना इत्यत्र असर्वविभक्तावविभक्तिनिमित्तस्योपसङ्ख्यानम् इति वार्तिकं तादृश अव्याप्तिदोष परिहाराय आरब्धं। कथं विना नाना इत्यत्र अव्याप्तिदोषः भवति इत्यत्र वार्तिकमिदमुक्तं सर्वविभक्तिर्ह्यविशेषात् इति। तत्र ना प्रत्ययस्य नाय् प्रत्ययस्य च उद्भवे न कापि विभक्तिः निमित्तत्वेन आश्रिता, अतः सर्वविभक्तिः अयं विनाशब्दः नानाशब्दोऽपि भवति इति वार्तिकस्य आशयः। अतः अत्र अव्ययसंज्ञा न प्राप्नोति इति अव्याप्तिदोषः इति भावः। एवमेव त्रलादीनाञ्चोपसङ्ख्यानं ततः तत्र इत्यादावपि अव्ययसंज्ञा न प्राप्नोति इति अत्र उक्तं। कथं तत्रापि अव्याप्तिदोषः इति तस्य पाठ्यस्य अथवा तस्य भागस्य अध्यापनसन्दर्भे मया उच्यते। अनन्तरं तद्धितश्च सर्वविभक्तिः इति सूत्रस्थाने अविभक्तिः इति न्यासः कर्तुं शक्यते वा इति कश्चन पूर्वपक्षः प्रवर्तते। न शक्यते इत्यपि समाधानम् उच्यते। एवमेव। अलिङ्गमसङ्ख्यम् इति न्यासः कर्तुं शक्यते वा इति प्रथमतः पूर्वपक्षः क्रियते, स च पूर्वपक्षः निराक्रियते। सिद्धन्तु पाठात् इति अनन्तरम् एकं वार्तिकम्, अथवा पूर्वोक्तन्यासद्वयमपि अदुष्टम् इत्यपि तत्र प्रतिपादितम्। अविभक्तिः इति न्यासोऽपि कर्तुं शक्यते, अलिङ्गमसङ्ख्यम् इत्यपि न्यासः कर्तुं शक्यते इति प्रतिपादितं वर्तते। असर्वविभक्तिरिति न्यासोऽपि नाम यथासूत्रमपि सङ्गच्छते इत्यपि प्रतिपाद्यते। कथं विना नाना इत्यत्र अव्ययसंज्ञायाः अव्याप्तिदोषः नास्ति इत्यपि तत्र प्रतिपाद्यते। अनन्तरम् असर्वविभक्त्यव्ययम् इति न्यासः कर्तुं शक्यते वा इति कश्चन पूर्वपक्षः प्रवर्तते, न शक्यते इति तस्य न्यासस्य खण्डनमपि क्रियते। अनन्तरं स्वरादिनिपातमव्ययम् इति सूत्रेण या अव्ययसंज्ञा उक्ता सा परमोच्चैः परमनीचैः इत्यादौ न प्राप्नोति इति आशङ्क्य तत्र समाधानम् उक्तम्। अन्ततः अव्ययमिति महतीयं संज्ञा क्रियते इत्यपि प्रतिपादितम्। अयञ्च उपोद्घातः भवतां सौकर्याय सङ्ग्रहेण मया उक्तः। तद्धितश्च सर्वविभक्तिः इति सूत्रस्य सिद्धान्तकौमुदीरीत्या सामान्यरूपेण अर्थः भवतां सौकर्याय मया प्रथमतः प्रतिपाद्यते। तद्धितः च असर्वविभक्तिः इति पदच्छेदः। स्वरादिनिपातमव्ययम् इति सूत्रात् अव्ययम् इत्यनुवर्तते। असर्वा विभक्तिः यस्य सः असर्वविभक्तिरिति तद्धितस्य विशेषणम्। असर्वविभक्तिः तद्धितः अव्ययसंज्ञकः स्यादिति अर्थः। यस्मात् सर्वा विभक्तिः नोत्पद्यते तद्धितान्तः सः अव्ययसंज्ञः स्यात् इति सिद्धान्तकौमुद्याम् अर्थः उक्तः। ततः तत्र इत्याद्युदाहरणं। तत्र पञ्चम्यास्तसिलु इति तसिल् प्रत्ययः ततः इत्यत्र, सप्तम्यास्त्रलु इति सूत्रेण त्रल् प्रत्ययः तत्र इत्यत्र। तद्धितश्च सर्वविभक्तिः इति सूत्रमिदं संज्ञाविधायकं शास्त्रम्। संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति प्रतिषेधः वर्तते किल। सः तदन्तग्रहणप्रतिषेधः अत्र न प्रवर्तते इति वक्तव्यं। कथमिति उपपाद्यते। केवलात् तद्धितात् कस्या अपि विभक्तेः अनुत्पत्त्या असर्वविभक्तिः इति विशेषणमेव व्यर्थं स्यात् अस्मिन् सूत्रे। अतः तद्विशेषणसामर्थ्यात् अत्र शब्दरूपं विशेष्यमादाय तद्धितान्तः इति अर्थः तदन्तविधिः वक्तव्यः। प्रयोजनं सर्वनामाव्ययसंज्ञायाम् इति वाचनिकः तदन्तविधिः वर्तते किल। अतः तद्धितान्तस्य अव्ययसंज्ञा विज्ञास्यते इत्याशयः। नाम असर्वविभक्तिः यः तद्धितः तदन्तः अव्ययसंज्ञकः स्यात् इति सूत्रस्य अर्थः फलितः। अपि च अन्योपि विषयः वर्तते। केवलानां तद्धितानाम् अव्ययसंज्ञायां प्रयोजनाभावः प्रयोजकाभावश्च। यदि तदन्तस्य अव्ययसंज्ञा स्यात् तर्हि किं प्रयोजनं? सुबुत्पत्तिरेव प्रयोजनम्। एवं न व्येतीति अव्ययमिति अन्वर्थसंज्ञालब्धो अर्थः प्रयोजकश्च वर्तते। अतः अस्मिन् सूत्रे संज्ञाविधौ इति प्रतिषेधः न प्रवर्तते इति भावनीयम्। इदानीं तद्धितश्चासर्वविभक्तिः इति सूत्रस्य कश्चन अव्याप्तिदोषः प्रतिपाद्यते। तत्र प्रथमतः असर्वविभक्तिः इत्यत्र वृत्तिकारेण एवं व्याख्यातम्, असर्वा विभक्तिः यस्य सः असर्वविभक्तिरिति। अत्र असर्वा विभक्तिः यस्य सः इत्यत्र द्विधा अर्थः वक्तुं शक्यते। तत्र प्रथमतः यस्य तद्धितस्य असर्वा विभक्तिः कार्या, अर्थात् यस्मात् न सर्वा विभक्तिः उत्पद्यते इत्यर्थः यदि स्वीक्रियते तदा न कश्चन दोषः। परन्तु यदा तु यस्य तद्धितस्य उत्पत्तौ निमित्तत्वेन असर्वा विभक्तिः आश्रिता सः असर्वविभक्तिः इत्यर्थः यदि प्रतिपाद्यते तदा सर्वदा इत्यादौ अव्ययसंज्ञा सिद्ध्यति। तत्र दाप्रत्ययस्य सप्तमी विभक्तिरेव उत्पत्तौ निमित्तम्। अतः सर्वदा इत्यादौ अव्ययसंज्ञा सिद्ध्यति, परन्तु विना नाना इत्यादौ अव्ययसंज्ञा तु न सिद्ध्यति। कथं न सिद्ध्यति इति इदानीमेव मया प्रतिपाद्यते। विना नाना इत्यादौ अव्ययसंज्ञा न प्राप्नोति इति मया उक्तं किल। कथमित्युक्तौ मया उच्यते, विनैभ्यां नानायौ न सहेति सूत्रेण नाप्रत्ययस्य नाय् प्रत्ययस्य च उत्पत्तौ न काचिद् विभक्तिराश्रिता। अतः विना नाना इत्यत्र अव्ययसंज्ञा न प्राप्नोति। न काचिद् विभक्तिः निमित्तत्वेन आश्रिता इत्युक्तौ सर्वविभक्तिरयं भवति इत्याशयः, असर्वविभक्तिः न भवति इत्याशयः। अतः विना नाना इत्यत्र अव्ययसंज्ञा सिद्ध्यर्थं वार्तिकमिदम् आरभ्यते, असर्वविभक्तावविभक्तिनिमित्तस्योपसङ्ख्यानम् इति। असर्वविभक्ताविति वार्तिकस्य अयमर्थः, असर्वविभक्तौ यस्य तद्धितस्य उत्पत्तौ निमित्तत्वे असर्वा विभक्तिः आश्रिता इत्यर्थस्वीकारे अविभक्तिनिमित्तस्य अर्थात् अश्रूयमाण विभक्तिकम् अव्ययम् अविभक्ति, अविभक्तिनिमित्तं यस्य तत् अविभक्तिनिमित्तं विनेति नानेति। अयि भोः पश्यन्तु, विना नाना इति पदद्वयसिद्धौ किं निमित्तम्? अविभक्तिनिमित्तम्, अव्ययं निमित्तम्। अत्र विनैभ्यामिति सूत्रेण नाप्रत्ययोत्पत्तौ नाय् प्रत्ययोत्पत्तौ च विनयौ अव्यये एव निमित्ते आश्रिते किल। अतः अविभक्तिनिमित्तस्य तस्य विनेत्यस्य नानेत्यस्य च अव्ययसंज्ञा सिद्ध्यर्थं सूत्रे उपसङ्ख्यानं कर्तव्यम् इति वार्तिकस्य अर्थः। कुतः विना नाना इत्यत्र अव्ययसंज्ञा न प्राप्नोति? तद्धितश्च सर्वविभक्तिः इति सूत्रेण प्रकृतसूत्रेण कुतो न सिद्ध्यति इति चेत् वार्तिककारैः उच्यते सर्वविभक्तिर्ह्यविशेषात् इति। सर्वविभक्तिः हि अविशेषात्। अयं विनेति शब्दः नानेति शब्दः सर्वविभक्तिः भवति, असर्वविभक्तिः न भवति। कुतः? अविशेषात्, विशेषस्य कस्यापि अनाश्रयणात्। अर्थात् नहि विनैभ्याम् इत्यत्र प्रतिनियता काचिद्विभक्तिः आश्रिता, एवञ्च विशेषतः कस्या अपि विभक्तेः निमित्तत्वेन अनाश्रयणात् सर्वविभक्तिकोऽयं भवति, न असर्वविभक्तिः। एवञ्च सर्वविभक्तिकत्वेन विना इत्यस्य नाना इत्यस्य च तद्धितश्च सर्वविभक्तिः इति सूत्रेण अव्ययसंज्ञा न प्राप्नोति। एतावत्पर्यन्तं सर्वविभक्तिकत्वेन विनेत्यस्य नानेत्यस्य च अव्ययसंज्ञायाः अप्राप्तत्वेन तस्य उपसङ्ख्यानं कर्तव्यम् इत्युक्तं किल। इदानीम् अपरं वार्तिकं त्रलादीनाञ्चोपसङ्ख्यानम् इति। त्रलादीनामपि अस्मिन् अव्ययसंज्ञाविधायकसूत्रे उपसङ्ख्यानं कर्तव्यम् इति। भोः, इदमेकं पश्यन्तु। तसिल् प्रत्ययः शास्त्रे प्रथमतया उक्तः किल, पञ्चम्यास्तसिल् इति। अतः तसिलादीनाञ्चोपसङ्ख्यानम् इति वार्तिककारेण वक्तव्यम्। त्रलादीनामिति कथमुक्तम् इत्युक्तौ अत्र एवं वक्तव्यं, वार्तिके आदिशब्दस्य प्रकारवाचित्वेन तसिलपि गृह्यते इति वक्तव्यम्। पञ्चम्यास्तसिलु सप्तम्यास्त्रलु इत्यादि सूत्रविहितानां तसिल् त्रल् इत्यादीनाम् अव्ययसंज्ञायाम् उपसङ्ख्यानं कर्तव्यम् इति। अयि भोः, एतेषाम् अव्ययसंज्ञा कुतो न सिद्ध्यति? अविशेषेण विहितत्वात् इति। पूर्वोक्त एव हेतुः अत्रापि स्वीक्रियते। अविशेषेण विहितत्वात् एतेषामपि अव्ययसंज्ञा न सिद्ध्यति इति। अयि भोः, पञ्चम्यास्तसिल् इति तसिलुत्पत्तौ पञ्चमी विभक्तिः आश्रिता, सप्तम्यास्त्रल् इति त्रलुत्पत्तौ सप्तमी विभक्तिः आश्रिता। विशेषेण विहितत्वमेव एतेषां वर्तते, अविशेषेण विहितत्वमिति कथं वा उच्यते भवद्भिः इत्युक्तौ इतराभ्योऽपि दृश्यन्ते इति वार्तिकं तत्र अस्ति। एवञ्च सर्वविभक्तिनिमित्तत्वं तसिलः त्रलश्च सिद्धम्। एवञ्च सर्वविभक्तिनिमित्तत्वात् त्रलादीनां संज्ञायाः अप्राप्तिः इति कृत्वा एतेषामपि त्रलादीनाम् उपसङ्ख्यानं नाम अव्ययसंज्ञाविधायके अस्मिन् सूत्रे उपसङ्ख्यानं कर्तव्यम्। विना नानाशब्दयोः त्रलादीनाञ्च प्रकृतसूत्रेण अव्ययसंज्ञा न प्राप्नोति। कुतः? सर्वविभक्तिकत्वात्, असर्वविभक्तिकत्वाभावात्। अतः तेषाम् उपसङ्ख्यानं कर्तव्यम् इत्युक्तं किल। इदानीं तेषां सर्वेषामपि अव्ययसंज्ञासिद्ध्यर्थं कश्चन उपायः उच्यते। इदानीं तद्धितश्च सर्वविभक्तिः इति प्रकृतसूत्रस्थाने अविभक्तिः इति न्यासः क्रियते। अविभक्तिः इति नूतनसूत्रस्य अयमर्थः भवति, प्रयोगे अश्रूयमाणविभक्तिः अव्ययं स्यात् इत्यर्थः। प्रयोगे इत्युक्तौ प्रयोगमात्रे विभक्त्यभावः विवक्षितः। अतः दधि मधु इत्यादौ अव्ययसंज्ञायाः आपत्तिर्नास्ति, दध्नि इत्यादौ विभक्तिश्रवणात्। एवञ्च प्रयोगमात्रे अश्रूयमाणविभक्तिः अव्ययं स्यात् इति सूत्रस्य अर्थः। ततः तत्र विना नाना इत्यादौ ते शब्दाः। अश्रूयमाण विभक्तिशब्दाः, प्रयोगमात्रे अश्रूयमाणविभक्तिशब्दाः। अतः तत्र अव्ययसंज्ञा अनेन न्यासेन अविभक्तिः इति न्यासेन सिद्ध्यति इति कश्चन पूर्वपक्षः आगतः। अविभक्ता वितरेतराश्रयत्वादप्रसिद्धिः इति वार्तिकम्। तद्धितश्च सर्वविभक्तिः इति सूत्रस्थाने अविभक्तिः इति न्यासः कृतः किल, परन्तु तस्मिन् न्यासे इतरेतराश्रयदोषात् संज्ञायाः अप्रसिद्धिः नाम संज्ञा अव्ययसंज्ञा वक्तुं नैव शक्यते इति। इतरेतराश्रयो नाम अन्योन्याश्रयः इत्यर्थः। कथम् अत्र अन्योन्याश्रयदोषः भवति इत्युक्तौ अत्रेदं भाष्यं वर्तते। सत्यविभक्तित्वे संज्ञया भवितव्यं, संज्ञया च अविभक्तित्वं भाव्यते, तत् इतरेतराश्रयं भवति, इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते इति। अयमाशयः। अव्ययसंज्ञायां सत्याम् अविभक्तिकत्वं भवति। अयि भोः, अव्ययसंज्ञा प्रवृत्त्यनन्तरमेव किल अव्ययादाप्सुपः इति सुपः लुग् भवति। अविभक्तिकत्वं स्वाभाविकमिति तु नैव मन्तव्यम् अस्माभिः। यदि अविभक्तिकत्वस्य स्वाभाविकत्वं स्यात् तर्हि अव्ययादाप्सुपः इति सूत्रमेव व्यर्थं स्यात्। एवञ्च किमागतम्? अव्ययसंज्ञायां सत्याम् अविभक्तिकत्वं भवति, अविभक्तिकत्वाच्च अव्ययत्वं सिद्ध्यति इति रीत्या इतरेतराश्रयदोषः। इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते, अतः अविभक्तिः इति न्यासः नैव कार्यः। विना नानाशब्दयोः त्रलादीनाञ्च अव्ययसंज्ञासिद्ध्यर्थम् अन्यः उपायः इदानीम् उच्यते। तद्धितश्च सर्वविभक्तिः इति सूत्रस्थाने अलिङ्गमसङ्ख्यम् इति न्यासः क्रियते। लिङ्गसङ्ख्यारहितं यत् तदव्ययं स्यात् इति सूत्रस्य अर्थः। एवञ्च लिङ्गसङ्ख्यारहितत्वेन विना नानाशब्दयोः एवं तत्र ततः इत्यादि शब्दानाञ्च अव्ययसंज्ञा सिद्ध्यति किल, उपसङ्ख्यानस्य आवश्यकता नास्ति किल, अतः अलिङ्गमसङ्ख्यम् इति न्यास एव भवतु इति पूर्वपक्षः। परन्तु तथा वक्तुं नैव शक्यते। अलिङ्गमसङ्ख्यम् इति अस्मिन्नपि कल्पे इतरेतराश्रयदोषः भवति। पश्यन्तु, अलिङ्गासङ्ख्यत्वे सति अव्ययसंज्ञा भवति, अव्ययसंज्ञया च अलिङ्गासङ्ख्यत्वं भाव्यते, तदेतत् इतरेतराश्रयं भवति, इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते। अविभक्तिः इति न्यासे यः दोषः अस्ति स एव दोषः अलिङ्गमसङ्ख्यम् इति न्यासेऽपि वर्तते इति द्योतनाय वार्तिककारैः वा शब्दः प्रयुक्तः, अलिङ्गमसङ्ख्यमिति वा इति। वस्तुतः अलिङ्गमसङ्ख्यम् इति न्यासे अन्योन्याश्रयदोषः नास्ति। कथमित्युक्तौ अलिङ्गता असङ्ख्यता च नेदं वाचनिकम्, अर्थात् संज्ञया न भाव्यते, किन्तु स्वाभाविकमेतत् अलिङ्गता असङ्ख्यता च यद्धर्मद्वयं तत् स्वाभाविकम्। भाष्ये एवमुक्तं तद्यथा समानमीहमानानां चाधीयानां च केचित् अर्धैर्युज्यन्ते अपरे न। तत्र किमस्माभिः कर्तुं शक्यं स्वाभाविकमेतत् इति। एवञ्च अलिङ्गता असङ्ख्यता च स्वाभाविकम् इति कृत्वा अव्ययसंज्ञया अलिङ्गता असङ्ख्यता च भाव्यते इति नैव वक्तव्यम्। एवञ्च अन्योन्याश्रयदोषः नास्ति। तथापि अर्थात् इतरेतराश्रयदोषाभावेपि अलिङ्गमसङ्ख्यमिति न्यासः नैव कर्तव्यः। कुतः इत्युक्तौ उच्यते सिद्धन्तु पाठात् इति वार्तिकं। पाठाद्वा सिद्धमेतत् इत्यर्थः। सिद्धन्तु पाठात् इति वार्तिकम् आरब्धं किल, अनेनैव वार्तिकेन अर्थात् पाठादेव सिद्धम् इति कथनात् विना नानेति शब्दयोः त्रलादीनाञ्च अव्ययसंज्ञा सिद्ध्यति इति कृत्वा तेषाम् अव्ययसंज्ञा सिद्ध्यर्थम् उपसङ्ख्यानं नैव कर्तव्यम् इति वार्तिकस्य सम्पूर्णतया अर्थः। पाठः एवं क्रियते। तसिलादयः प्राक् पाशपः अर्थात् पञ्चम्यास्तसिलु इत्यारभ्य याप्ये पाशप् इति पर्यन्तं षस्प्रभृतयः प्राक् समासान्तेभ्यः अर्थात् बह्वल्पार्धाच्छस् इत्यारभ्य समासान्ताः इति सूत्रात् प्राक् मान्तः किमे तिङव्ययेति आम् अमुच छन्दसि इति अम् एतौ मान्त प्रत्ययौ। तसिवती प्रतियोगे पञ्चम्यास्तसिः इति तसिश्च इति च तसिः तेन तुल्यं क्रियाचेद्वतिः इति वतिः कृत्वोऽर्थः कृत्वसुचु सुचु धा इति त्रयः कृत्वोऽर्थाः। सूत्राण्यपि मया उच्यन्ते। संख्याया क्रियाभ्यावृत्तिगणने कृत्वसुचु द्वित्रिचतुर्भ्यः सुचु विभाषा बहोर्धा इति कृत्वोऽर्थप्रत्ययविधायक सूत्राणि। एवं रीत्या पाठः कर्तव्यः। अथवा अविभक्तिः इति न्यासोऽपि अदुष्टः इति इदानीं प्रतिपाद्यते। अविभक्तिः शब्दः अव्ययसंज्ञः भवति इत्यर्थः किल। पूर्वमुक्तः इतरेतराश्रयदोषः नैव वक्तुं शक्यते। ये वैयाकरणाः विभक्तिलोपम् आरभमाणाः अविभक्तिकान् शब्दान् प्रयुञ्जते। अयि भोः, ये अवैयाकरणाः ते अपि अविभक्तिकान् शब्दान् प्रयुञ्जते। ते अवैयाकरणाः लौकिकपुरुषाः एकत्वादीनाम् अर्थानाम् अभिज्ञा एव। तथापि अव्ययेभ्यः एकत्वादिबोधकविभक्तिः न प्रयुञ्जते ते। अतो ज्ञायते अर्धरूपमेव एतत् एवं जातीयकं येनात्र विभक्तिः न भवतीति। एवञ्च संख्याभावादेव विभक्तेः अनुत्पत्तिः इति ज्ञायते। अयि भोः, यदि सहजतया विभक्तेः अनुत्पत्तिः इति भवद्भिः यद्युच्यते तर्हि अव्ययादाप्सुपः इति सूत्रं किमर्थं व्यर्थं किल इत्युक्तौ अव्ययादाप्सुपः इति सूत्रं तु न्यायसिद्धायाः अनुत्पत्तेः अन्वाख्यापकम् इति वक्तव्यम्। एवम् अलिङ्गमसङ्ख्यम् इति न्यासोऽपि अदुष्टः इति इदानीं प्रतिपाद्यते। अव्ययानां द्वैविध्यं वर्तते, किञ्चिदव्ययं विभक्त्यर्थप्रधानं, किञ्चित् क्रियाप्रधानं वर्तते। उच्चैः नीचैः इति विभक्त्यर्थप्रधानं, हिरुक् पृथक् इति क्रियाप्रधानम् अव्ययम्। एवं तद्धितोऽपि तत्र यत्रेति विभक्त्यर्थप्रधानः, विना नानेति क्रियाप्रधानः। न चैतयोः अर्थयोः लिङ्गसङ्ख्याभ्यां योगः अस्ति। अतः अलिङ्गमसङ्ख्यम् इति न्यासोऽपि कर्तुं शक्यते, अतो नान्योन्याश्रयः। तद्धितश्च सर्वविभक्तिः इति यथा न्यासोऽपि सङ्गच्छते इति इदानीं प्रतिपाद्यते। असर्वविभक्तिः इत्युक्तावपि न दोषः। अयि भोः, विना नाना इत्यादौ अव्याप्तिः दोषः इति इतः प्राक् उक्तम् इत्युक्तौ उच्यते न दोषः। एकस्मिन् एकवचनं, द्वयोर्द्विवचनं, बहुषु बहुवचनम् इति अतिबहुव्यर्थं क्रियते इति भाष्यं। भोः, एवं सूत्रपाठः नास्ति, परन्तु द्व्याकयोर्द्विवचनैकवचने बहुषु बहुवचनमिति वर्तते किल, तथा गुरुभूतं नैव कर्तव्यम्। एवं लघुभूतः न्यासः क्रियते, एकवचनम् उत्सर्गतः करिष्यते, एकस्मिन् एकत्वे इति नैव उच्यते, एकवचनम् इति प्रथमतः सूत्रम्। अनन्तरं द्विबह्वोः द्विवचन बहुवचने इति न्यासः क्रियते। एवञ्च एकत्वे एकवचनमिति नास्ति, एकवचनम् इत्येव सूत्रम्। एकवचनं तु एकस्मिन्नपि भविष्यति, एकत्वाभावेऽपि भविष्यति। एकत्वाभावे भविष्यति इत्युक्तौ द्वित्वे बहुत्वे वा भवति वा? न भवति। तत्र द्विबह्वोः द्विवचन बहुवचने इति सूत्रं बाधकं भवति। एवञ्च एकत्वाभावेऽपि भवति इत्युक्तौ नैव दोषः इति भवद्भिर्मन्तव्यम्। एवञ्च एकत्वाभावेऽपि अलिङ्गासङ्ख्येभ्यः अव्ययेभ्यश्च एकवचनं भवति। न च अपि एवं विग्रहः करिष्यते सूत्रे, न सर्वाः असर्वाः, असर्वाः विभक्तयो यस्मात् सः असर्वविभक्तिरिति। तथा विग्रहे दोषः, यतः सर्वशब्दस्य प्रकारकार्त्स्न्येऽपि वृत्तेः हेतोः एकवचनमात्रोत्पत्तावपि सर्वाः विभक्तयः सप्त अव्ययेभ्यः उत्पद्यन्ते इति असर्वविभक्तित्वं न स्यात्। किन्तु असर्वविभक्तिः इत्यत्र एवं विग्रहः उच्यते, न सर्वा असर्वा, असर्वा विभक्तिः यस्मात् सः असर्वविभक्तिः। एवञ्च एवं रीत्या विग्रहोक्तौ न दोषः। द्रव्यकार्त्स्न्यवृत्तिः सर्वशब्दः, एकवचनमात्रोत्पत्तौ निरवशेषा विभक्तिः नोत्पन्ना इति कृत्वा असर्वविभक्तित्वं भवत्येव। यदि प्रथमातिक्रमे कारणाभावात् प्रथमाविभक्तेरेव एकवचनम् अव्ययेभ्यः उत्पद्यते इति अङ्गीक्रियते, तदा असर्वाः विभक्तयः यस्मात् सः इति विग्रहे आश्रितेऽपि न दोषः इति कैयटेन उक्तम्। इदानीम् असर्वा विभक्तिः यस्मात् सः असर्वविभक्तिः इति विग्रहः अङ्गीकृतः किल। तदानीम् असर्वविभक्त्यव्ययम् इत्येव सूत्रमस्तु। कुतः? तद्धितश्चासर्वविभक्तिः इति सूत्रम्। असर्वविभक्त्यव्ययम् इत्येव सूत्रमस्तु। असर्वविभक्ति इत्येव सूत्रमस्तु इति आशयः। यतः अव्ययपदम् अनुवर्तते किल। असर्वविभक्त्यव्ययम् इत्येव सूत्रमस्तु इत्यस्य असर्वविभक्ति इत्येव भवतु इत्याशयः भवतु। असर्वविभक्त्यव्ययम् इति न्यासे किं लाघवं? पञ्चसूत्री नैव कर्तव्या इत्युक्तं। स्वरादिनिपातमव्ययं, तद्धितश्चासर्वविभक्तिः, कृन्मेजन्तः, क्त्वातोऽसुन् कसुनः, अव्ययीभावश्च एषा पञ्चसूत्री नैव कर्तव्या इति। कुतः? तत्र सर्वत्रापि असर्वविभक्तित्वस्य तुल्यत्वात् इति चेत् तथा वक्तुं नैव शक्यते। असर्वविभक्त्यव्ययम् इति न्यासः नैव कर्तुं शक्यते। तथा सति एकः, द्वौ, बहवः इत्यत्रापि एकशब्दस्य, द्विशब्दस्य, बहुशब्दस्यापि अव्ययसंज्ञा प्रसज्येत। कुतः? एकशब्दात् एकवचनमेव प्रवर्तते, द्विशब्दात् द्विवचनमेव प्रवर्तते, बहुशब्दात् बहुवचनमेव प्रवर्तते। असर्वविभक्तित्वं तत्रापि वर्तते इति तत्रापि अव्ययसंज्ञा प्रसज्येत। अतः तत्र अतिव्याप्तिवारणार्थं भवद्भिः किं कर्तव्यं? तद्धितग्रहणं कर्तव्यं। यदा तद्धितग्रहणं क्रियते तदा कृन्मेजन्तः इत्यादि पञ्चसूत्राण्यपि कर्तव्यान्येव। पञ्चसूत्राणि इति मया उक्तं। तद्धितश्चासर्वविभक्तिः इति सूत्रं गतमिति यदि भवद्भिः भाव्यते तदानीं कृन्मेजन्त इत्यादि चत्वारि सूत्राणि आहत्य पञ्चसूत्राण्येव कर्तव्यानि। पञ्चसूत्रस्थाने असर्वविभक्त्यव्ययम् इति न्यासस्तु नैव कर्तव्यः। स्वरादिनिपातमव्ययम् इति सूत्रेण पाठेन अव्ययसंज्ञा या उक्ता सा उच्चैः नीचैः इत्यत्र भवति सत्यं, परमोच्चैः परमनीचैः इत्यत्र कथं भवति? तेन सूत्रेण अव्ययसंज्ञा न प्राप्नोति इत्युक्तौ इदं समाधानं प्रयोजनं सर्वनामाव्ययसंज्ञायाम् इति तदन्तविधिना भविष्यति इति। उच्चैः शब्दान्त शब्दः इत्युक्तौ परमोच्चैः शब्दः भवति, परमनीचैः शब्दः भवति इति तत्रापि अव्ययसंज्ञा प्रवर्तते। अयि भोः, यदि तदन्तविधिः अङ्गीक्रियते तत्र तदानीम् अत्युच्चैः, अत्युच्चैसौ, अत्युच्चैसः इत्यादावपि अव्ययसंज्ञा स्यात्। कुतो न भवति इत्युक्तौ उपसर्जनत्वात् तत्र अव्ययसंज्ञा न प्रवर्तते इति समाधानम्। सर्वनामसंज्ञायां यः उपसर्जनप्रतिषेधः प्रकृतः अस्ति सः अत्रापि अनुवर्तिष्यते। अयि भोः, तत्र उपसर्जनप्रतिषेधः प्रत्याख्यातः, कथम् अत्र अनुवृत्तिः इत्युक्तौ यदि सः प्रत्याख्यायते तत्रस्थ प्रत्याख्यानरीत्यैव अत्रापि प्रत्याख्यानं। महतीयं संज्ञा क्रियते अव्ययमिति, अतः उपसर्जने न अव्ययसंज्ञा प्रसक्तिः इति। भो पश्यन्तु, परमोच्चैः परमनीचैः इत्यादौ उच्चैः शब्दस्य यो अर्थः तस्य प्राधान्यं वर्तते। अत्युच्चैः अत्युच्चैसौ इत्यादौ उच्चैः शब्दस्य यो अर्थः तस्य उपसर्जनत्वमेव अस्ति, अर्थात् प्राधान्यं नास्ति। अतः अव्ययमिति महती संज्ञा कृता इति हेतोः उपसर्जने तत्र अव्ययसंज्ञा न प्रवर्तते इति भावनीयम्। अव्ययमिति महतीयं संज्ञा इत्युक्तं किल, तत्प्रयोजनम् अन्वर्थसंज्ञा यथा विज्ञायेत न व्येतीत्यव्ययम् इति। क्व पुनः न व्येति? स्त्री पुं नपुंसकानि एकत्व द्वित्व बहुत्वानि च सत्त्वगुणाः। एतान् अर्थान् केचिद् वियन्ति केचित् न वियन्ति, ये न वियन्ति तदव्ययम्। अन्ततः इयं कारिका वर्तते सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम् इति। एवं रीत्या तथितश्च सर्वविभक्तिः इति सूत्रं सम्पूर्णं व्याख्यातं मया अध्यापितं च।